अभिवादये अहमस्मि गवीषद् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। सर्वप्रथमं सर्वेभ्यः नवरात्रपर्वणः रमज़ान् पर्वणः च शुभकामनाः। अथ प्रमुखवार्ताः। पञ्जाबराज्ये अद्य पुनरपि कृषकाणां प्रदर्शनं। स्वीयाः पृच्छाः आलक्ष्य कृषकाः आपदलस्य मन्त्रिणां विधायकानां च गृहेषु कुर्युः प्रदर्शनम्। भूकंपप्रभावितयोः म्यांमार थाईलैंड देशयोः आपदुद्धाराभियानं प्रवर्तमानं। विपक्षेण सप्ताहद्वयावधये अवरुद्धं सैन्याभियानं। भारतं समेत्य अनेकदेशाः सहायतार्थम् अग्रे आगताः। नेपालदेशस्य प्रधानमन्त्री स्वदेशस्य संसदि अद्य वक्तव्यं स्वकं प्रकाशयेत्। देशे राजतन्त्रस्थापनापरां याचनामुद्दिश्य प्रवर्तमानविरोधस्थितिं स्पष्टयेत् असौ। ट्रम्प इत्येतस्य ईरान देशाय तर्जनं। संयुक्तराज्यामेरिकादेशेन सह परमाणुसहमतिं न कर्तुं विस्फोटाक्रमणार्थं सिद्धः स्यात् ईरानदेशः। ट्रम्प इत्येषः सञ्चेतनां प्रकाशितवान् यत् अदृष्टपूर्वान् विस्फोटान् सम्मुखीकुर्यात् ईरानदेशः। देशे अद्य ईद उल फितर इति पर्वालक्ष्य उत्साहः। राष्ट्रपतिपदासीना उक्तवती यत् भ्रातृभावस्य सहयोगस्य करुणायाः च भावनां दृढां करोति ईद इत्येतत् पर्व। अपरत्र चैत्रनवरात्रावसरे मातुः धाम्नि वैष्णोदेवी मन्दिरे श्रद्धामयमस्ति वातावरणम्। अथ वार्ताः विस्तरेण। पञ्जाबराज्ये अद्य पुनरपि कृषकाणां प्रदर्शनं भवेत्। स्वीयाः पृच्छाः आलक्ष्य कृषकाः तत्र आपदलस्य मन्त्रिणां विधायकानां च गृहेषु प्रदर्शनं कुर्युः। तावत् ध्यातव्यमस्ति यत् शम्भू-खनौरी सीमाक्षेत्रयोः विरोधप्रदर्शनं प्रायः समापितमस्ति। ये कृषकनेतारः निगृहीताः आसन् ते सर्वे मोचिताः अपि। साम्प्रतं पुनरपि पञ्जाबप्रशासनं विरुध्य ते कृषकाः प्रदर्शनं कुर्युः। सनातन नववर्षस्य शुभारंभावसरे ह्यः राष्ट्रीय स्वयंसेवक संघस्य प्रतिपदा कार्यक्रमे प्रधानमंत्री नरेंद्र मोदी सहभागम् अभजत। असौ नागपुरस्थितं स्मृतिमन्दिरं प्राप्य राष्ट्रीय स्वयंसेवक संघस्य संस्थापकस्य डॉक्टर हेडगेवार वर्यस्य प्रतिमाम् उद्दिश्य पुष्पाञ्जलिं समर्पितवान्। प्रधानमंत्री नरेंद्र मोदी नागपुर प्रवासे तावत् दीक्षाभूमिम् अपि गतवान्, यत्र असौ डॉक्टर बी.आर. अम्बेडकर इत्यस्य प्रतिमाम् उद्दिश्य श्रद्धाञ्जलिं समर्पितवान्। ध्यातव्यमस्ति यत् अत्र एव अम्बेडकर वर्येण 1895-1900 वर्षे सहस्राधिकैः स्वीयैः अनुयायिभिः सह बौद्धधर्मः अङ्गीकृतः आसीत् इति। प्रधानमंत्री मोदी नागपुरे उक्तवान् यत् वसुधैव कुटुम्बकम् इत्येषः अस्माकं मन्त्रः सम्पूर्णसंसारे सम्प्रसृतः अस्ति। संसारः तावत् अस्माकं मन्त्रम् एतम् अस्मदीयकार्येषु अपि पश्यन् अनुभवन् च अस्ति इति। म्यांमार देशे अनुभूते भयङ्करभूकम्पे तावत् साहाय्यार्थं तत्परेषु देशेषु भारतं सर्वप्रथमं यद्धि ऑपरेशन ब्रह्मा इत्येतत् विशेषाभियानं सम्पादयत् अस्ति इति। दुनिया में कहीं भी प्राकृतिक आपदा हो, भारत पूरे मनोयोग से सेवा के लिए खड़ा होता है। अभी आपने कल ही देखा है, म्यांमार में इतना बड़ा भूकंप आया है। भारत ऑपरेशन ब्रह्मा के तहत वहां के लोगों की मदद के लिए सबसे पहले पहुंच गया है। जब तुर्की में भूकंप आया, जब नेपाल में भूकंप आया, जब मालदीव्स में पानी का संकट आया,
भारत ने मदद करने में घड़ी भर की भी देर नहीं की। युद्ध जैसे हालातों में हम दूसरे देशों से नागरिकों को भी सुरक्षित निकाल करके लाते हैं। नागपुरे माधव नेत्रालय प्रीमियम सेंटर इत्यस्य अपि आधारशिला स्थापनम् अभवत्। अत्रत्यं कार्यक्रमं सम्बोधयन् संघप्रमुखः मोहन भागवतः प्रतिपादितवान् यत् निस्वार्थभावेन समाजस्य सेवा एव संघ स्वयंसेवकेभ्यः प्रेरणाकार्यरूपम् इति। ये समाज मेरा है, इसलिए मेरा जो भी सामर्थ्य है वो लेके मैं इस समस्या के लिए जो कुछ कर सकता हूं करूंगा, करते रहूंगा, प्रामाणिकता से, निस्वार्थ बुद्धि से, तन मन धन पूर्वक। सब क्षेत्रों में संघ के स्वयंसेवक जो कार्यरत है इसी प्रेरणा से कार्यरत है। प्रधानमंत्री छत्तीसगढ़ राज्यस्य बिलासपुरे प्रायः 34,000,000,000 परियोजनानाम् उद्घाटनं शिलान्यासं च कृतवान्। एतासु परियोजनासु विद्युत् तैल वातेन्धनादि योजनाः समेत्य रेल शिक्षा मार्गावासादीनां योजनाः सम्मिलिताः आसन्। आदिवासिभ्यः ग्रामीणपरिवारेभ्यः च स्वगृहं प्रदातुं प्रधानमन्त्री आवास योजनायाः ग्रामीणप्रभागान्तर्गतं 3,00,000 लाभार्थिनां गृहप्रवेशः तत्र कारितः। प्रधानमन्त्री योजनायाः केभ्यश्चित् लाभार्थिभ्यः कुञ्चिकाः समर्पितवान्। तत्र सः उक्तवान् यत् कांग्रेस् दलीयेन प्रशासनेन कदापि निर्धनानां विषये न पृष्टं, परं राज्ये भाजपा प्रशासनेन प्रथमे एव मन्त्रिमण्डलीये निर्णये 18 लक्ष निर्धनेभ्यः गृहाणि निर्मातुं निर्णीतमस्ति। एषा एव अस्ति मोदिनः प्रत्याभूतिः, या हि प्रत्याभूतिपूर्तये अपि दृढतां प्रतिपादयति इति। प्रधानमंत्री नरेंद्र मोदी ह्यः मन की बात कार्यक्रममाध्यमेन देशवासिभिः सह संवादम् अकरोत्। तदीये कथने असौ खेलविषयमपि समाहृतवान्। खेलो इंडिया पैरा गेम्स इत्येताः प्रतियोगिताः दिव्यांगक्रीडकेभ्यः विशिष्टमञ्चत्वेन सिद्धमस्ति इति असौ प्रतिपादितवान्। प्रधानमंत्री नरेंद्र मोदी एतासु प्रतियोगितासु सहभागिनः सर्वान् अपि क्रीडकान् भृशं प्रशस्तवान्। तत्रैव प्रधानमंत्री योगस्य माहात्म्यं ख्यापयन् योगं स्वजीवनस्य अङ्गत्वेन आचरितुं जनानां प्रोत्साहनं कृतवान् इति। एकं भारतं श्रेष्ठं भारतम् इति भावम् आश्रित्य दृश्यमाने अनेकत्वे अपि एकत्वस्य दृष्टिस्थापनं नितराम् आवश्यकम्। एतद्दृष्टिस्थापनार्थं सत्यामपि भाषाविविधतायाम् एकतायाः तत्त्वानि अधिगन्तुम् अस्माभिः बहुत्र प्रयत्यते एव। संस्कृत-तमिल-भाषयोः अपि समास्थितिः तावत् एतस्मिन् सन्दर्भे समीक्षितुं शक्यते। एतस्मिन्नेव विषये तावत् अस्मदीयः सहयोगी डॉक्टर नारायण दत्त मिश्रः वाराणसीस्थ सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य संस्कृताचार्येण डॉक्टर के बिल्वेश शर्मणा सह लघुसंवादं साधितवान्। सम्पूर्णानन्द संस्कृत विश्वविद्यालये कश्चन दाक्षिणात्यः आचार्यः यः व्याकरणे अपि धुरीणत्वं भजते, अथ नाम दक्षिणवर्ती भाषाः याः सन्ति, दक्षिणवर्तिन्यः या भाषाः तासामपि विज्ञत्वं भजते। तर्हि महोदय, व्याकरणगतं साम्यं संस्कृत-तमिलगतं साम्यं वस्तुतः व्याकरणपरं किमस्ति इति कृपया भवान् विभावयतु। प्रथमं सर्वेभ्यः वणक्कम्। अनेनैव संस्कृत-तमिळयोः सङ्गमो जातः इति चिन्तयामः। तत्र तु संस्कृत इतरभाषापेक्षया इतरभाषासु व्याकरणं यद्वर्तते तद्भाषापेक्षया तमिळभाषायां यद् व्याकरणं दृश्यते, संस्कृतभाषायाः उल्लेखम् अकृत्वा पदानामपि विनियोगम् अकृत्वा तैः व्याकरणं निर्मितमिति इदम् अत्यन्तं यशसे भवति, कष्टतरञ्च। कुतः तदर्थं यथा आन्ध्रभाषादिव्याकरणं पश्यामः, तत्र यद्यपि भाषा आन्ध्रभाषा, सूत्राणि सर्वाणि संस्कृतभाषायां भवन्ति, तैः तथैव तेषां सूत्रनिर्माणं, वार्तिकनिर्माणं, भाष्यनिर्माणं यद्यपि विचारावसरे तेलुगु स्वकीयां भाषां योजयन्ति, परन्तु मुख्यं यद्वर्तते तत् संस्कृतभाषायामेव कथयन्ति। यतः ते संस्कृतप्रभाविताः एव सन्तः व्याकरणं स्वस्वभाषासु
सूत्राणि कासुचित् भाषासु सूत्राणि संस्कृते न सन्ति चेदपि संस्कृतबाहुल्यं तु अनुभूयते। यथा संस्कृतबाहुल्यं नानुभूयते तादृशी प्रायः जगतीतले एकैव भाषा अस्ति, सा तमिळभाषा इति। अतः तस्मिन् विषये ते सः ग्रन्थः दृढः। अत एव प्रकरणविच्छेदोपि यथा इदानीं ऐन्द्रव्याकरणं वा यत्किमपि भवतु, यथा व्याकरणे विच्छेदः तथा विच्छेदः तैः न कृतः। प्रकरणविभागः यः कोऽपि ग्रन्थः भवतु तस्मिन् प्रकरणविभागो मुख्यो भवति। इतरव्याकरणेषु प्रायः साम्यं दृश्यते, तत् साम्यम् अस्माकं तद् ग्रन्थे द्रष्टुं न शक्यते। तेषां अधिकारत्रयमेव अस्ति। अधिकारम् उच्चारणपद्धतिः, एवं शब्दपद्धतिः, अर्थपद्धतिः, तेषाम् उच्चारणपद्धतिः, तेषां वाळक्कळम् एवं तथा उच्चारणे इतरभाषासु तादृश उच्चारणं न भवति, तत्र नियमं कुर्वन्ति। तत्रैव तेषां रीतिरपि विलक्षणा। तद् दृष्ट्वा किञ्चित् इदानीं प्रायः 15th सेञ्चुरी वा 16th सेञ्चुरी वा मध्ये कश्चन विद्वान्, तस्य नाम्नि विवादः अस्ति, मुरलीधरा इति अस्ति, मास्तु नन्नूर् इति नाम्ना, नन्नूल् इति वदन्ति, ऊल् इत्युक्तौ ग्रन्थः इति मन्ये, अत्यन्तं योग्य, नल्ला इत्युक्तौ प्रायः योग्यः इति, अतः अत्यन्तं योग्यः ग्रन्थः इति नाम्ना स्यात्, अहम् इदं चिन्तयामि। ते एकः ग्रन्थः रचितः तमिळव्याकरणम् आधारीकृत्यैव, आधारस्तु तमिळव्याकरणं, रीतिस्तु संस्कृतभाषायाः, यथा संस्कृतज्ञाः अपि तत्र तुष्येयुः इत्यभिप्रायेण, यथा अत्र प्रकरणविभागः अस्ति, कारकप्रकरणं, स्त्रीप्रत्ययप्रकरणम् इति यथा विभागाः सन्ति, तथा विभागानेव तत्रापि सम्पाद्य संस्कृतस्य साम्यमेव अस्ति इति प्रदर्शयितुम् अस्मिन् ग्रन्थे प्रयासः कृतः इति श्रूयते। इति अनयोः तौल्यं बहु अनुभूयते। तर्हि नाम भाषात्रये वा संस्कृतस्य नाम कियान् प्रभावः इति तत्र विशदितवान् अत्र महोदयः। अहं तावत् दृश्याङ्कनकारेण ललितेन सह नारायणदत्तमिश्रः, DD न्यूस्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। तावत् पुनरपि सर्वेभ्यः नवरात्रपर्वणः, रमज़ान् पर्वणः च शुभकामनाः। देव्याः ब्रह्मचारिणी स्वरूपं नः रक्षेत्, सन्मार्गं च प्रदर्शयेत्। श्वः पुनः अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।